नमस्कारः पत्राचारद्वारा संस्कृतम् इति पाठ्यक्रमस्य द्वितीयसोपानस्य परिचयपुस् नामकपुस्तकस्य चतुर्थे पाठे भवतां सर्वेषां स्वागतम् अधुना वयं सुभाषितम् एकं पठामः स्वभावं न जहात्येव साधुरापद्गतोऽपि सन् कर्पूरः पावकस्पृष्टः सौरभं लभतेतराम् अस्मिन् सुभाषिते कठिनपदानाम् उच्चारणं तेषां विभागं च कुर्मः जहात्येव जहात्येव अस्य विभागः भवति जहाति एवा सुलभ उच्चारणाय अस्माभिः जहाति एवा इति अपि वक्तुं शक्यते द्वितीयं पदं साधुरा पदगतोपि साधुरा पदगतोपि ಅಸ್ಯ ಅ ವಿಭಗ ಸಾಧು ಆಪದ್ಗತ ಅಪಿ ಇತಿ ಕಥಂ ಇಧು ಆಪದಗತ ಅಪಿ ಸಾಧುರಾಪದ್ಗತೋಪಿ ಇತಿ ಸಾಧುರಪದ್ಗತ अधुना अस्य सुभाषितस्य पदविभागं पश्यामः स्वभावं न जहाति एव साधुः आपद्गतः अपि सन् कर्पूरः पावकस्पृष्टः सौरभम् अस्य सुभाषितस्य सुभाषित वर्तते अधुना अस्य अस्वयक्रम पशा साधु आपद्गतोपि सन् स्वभावं न यथा यहापूर पावकस्पृष्टः सन् सौरभम लभतेतरा अस्य सुभाषितस्य हिंदी भाषया प्रतिपदार्थ पठामः कर्पूर कपूर को छुआ गया अर्थात जला हुआ सौरभम और अधिक सुगंध देता है साधु सज्जन मनुष्य संकटग्रस्त होकर भी, स्वभाव न जहात अपने स्वभाव को नहीं छोड़ता अधुना अस्य सुभाषितस्य हिंदी भाषया तात्पर्य पठा जैसे कपूर को जलाने से भी वह अपने गुण को नहीं छोड़ता और अधिक सुगंध देता है वैसे ही सज्जन मनुष्य संकटग्रस्त होने पर भी अपने स्वभाव को नहीं छोड़ता अधुना सुभाषितस्य संस्कृत तात्पर्य पढ़ा सज्जना ये कष्टसमयेषु कथं कथम इति एतत् सुभाषितं कथयति कर्पूरः वस्तुतः सुगन्धवान् भवति यदि तं कर्पूरं वयम् अग्नौ स्थापयामः तर्हि तस्य सुगन्धः नष्टः भवति वा न खलु तर्हि किं भवति सुगन्धः इतोपि वर्धितः भवति तथा एव सज्जनपुरुषाः ये सन्ति अर्थात् साधुजनाः तेषां स्वभावः कष्टसमयेषु न्यूनः न भवति अपि तु तेषां गुणानां वर्धनम् एव भवति इति अस्य सुभाषितस्य मुख्य आशयः वर्तते अधुना अग्रिमं सुभाषितं पठामः गुणेषु क्रियतां यत्नः किमाटोपैः प्रयोजनं विक्रीयन्ते न घण्टाभिर्गावः क्षीरविवर्जिताः अस्मिन् सुभाषिते कठिनपदानि पश्यामः विक्रीयन्ते विक्रीयन्ते इति अस्य उच्चारणं भवति घण्टाभिर्गावः

క్షీరవివర్జిత వివర్జిత ఉచ్చారణం భవతి అధునా అస పదవిభాగం పఠాము గుణేశు క్రీయత యత్న కం ఆటోపై ప్రయోజనం విక్రీయ गावः क्षीरविवर्जिताः इति अस्य सुभाषितस्य पदविभागः वर्तते अधुना अन्वयक्रमं कथं भवति इति पश्यामः गुणेषु यत्नः क्रियताम् आटोपैः किं प्रयोजनं घण्टाभिः गावः क्षीरविवर्जिताः न अस्य सुभाषितस्य अन्वयक्रमः वर्तते अधुना सुभाषितस्य अस्य हिंदी भाषया प्रतिपदार्थं पठामः गुणेशु गुणों को आत्मसात करने के लिए प्रयत्न करने चाहिए बाहरी बाट से किम प्रयोजनम क्या लाभ है क्षीर विवर्जिता गाव दूध न देने वाली गायें घंटा भी निक्रियंते घंटा बांधने से बेची नहीं जाती अभी इस सुभाषित का तात्पर्य देखेंगे हिंदी में विश्व में गुणों का सम्मान होता है इसलिए गुणों को आत्मसात करने के लिए प्रयत्न करना चाहिए बाहरी ठाटबाट बाट का कोई लाभ नहीं होता ठीक वैसे ही जैसे दूध न देने वाली अर्थात गुणविहीन गाय के गले में कितनी ही सुंदर घंटियाँ बांधे तो भी उसे कोई नहीं खरीदता अधुना अस्य सुभाषितस्य संस्कृत भाषया तात्पर्यम् पश्यामः सद्गुणवतां पुरुषाणाम् एव सम्माननं भवति बाह्याडम्बरस्य सम्माननं न भवति इति एतत् सुभाषितं कथयति कथम् इति पश्यामः लोके या गौः दुग्धं ददाति तां गां सर्वे क्रेतुम् इच्छन्ति దుగ్ధవిహీనా గాం కెపి నేను తంఠే ఘంటా సు అలం అలంకృతా సుందరీ వాటి క్రేతుం నేంది కథవా తయోజనం నాస్తి లోకే యహ యొక్క ఆడంబరం కరోతి బాహ్యాడంబరం కరోతి గుణా తస్ వర్తన్ తం పురుషం కిచ్చింది కహ్యాడంబరే ప్రయోజనం నాస్ సద్గుణానామే ప్రయోజనం అతణవత पुरुषाणाम् एव लोके सम्माननं भवति इति अस्य सुभाषितस्य तात्पर्यार्थः वर्तते